दन्तैर्हीनः शिला बक्षि निर्जीवो बहुभाषक गुणस्युतिः समृद्धोऽपि परपादेन गच्छति शोभितोऽस्मि श्रिखण्डेन दीर्घैः पक्षैरलङ्कृतः राष्ट्रियो विहगश्चास्मि नित्यं पश्यन्ति मे जना पठितो नास्म्यहम् किञ्चित् तथापि साक्षरोऽस्म्यहम् पादैर्विनैव गच्छामि कथयामि विना मुखम् क्वचित् प्रस्तरतुल्योऽस्मि क्वचिच्च तरलं पुनः क्वचिद् वायु समम् मां पश्यन्ति सदा जनाः रेफादौ मकारोन्ते वाल्मीकि हि यस्य गायक सर्वश्रेष्ठम यस्य राज्यम वदको सौजनप्रिय धन्यवाद